सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। दशकं 6 विराट् स्वरूपम्। एवं चतुर्दश जगन् मह्यतां गतस्य पातालमेष तव पादतलं वदन्ति पादोत्वदेशमपि देवरसातलं ते कुल्भद्वयं खलु महातलमद्बुधात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुपाकयुगलं वितलातले त्वे चोणीतलं जगनम् अम्बरमङ्कनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तवस्तु पालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरपि अन्यैर्निबद्धव भुषे भगवन्नमस्ते त्वद्ब्रह्मरन्त्रपतमेश्वर विश्वघन्त छन्दांसि केशवगणस्तव केशपाशाः उल्लासि चिल्लियुगलं द्रिहिणस्य गेहम् भक्ष्माणि रात्रिदिवसौ सविता च नेत्रे
पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे निःशेषविश्वरचनाच्च कटाक्षमोक्षः निःशेषविश्वरचनाच्च कटाक्षमोक्षः निःशेषविश्वरचनाच्च कटाक्षमोक्षः कर्णौ दिशोऽस्मि युगलं तव नासिके त्वे कर्णौ दिशोऽस्मि युगलं तव नासिके त्वे कर्णौ दिशोऽस्मि युगलं तव नासिके त्वे लोभत्रभे च भगवन् अधरोत्तरोष्टौ लोभत्रभे च भगवन् अधरोत्तरोष्टौ लोभत्रभे च भगवन् अधरोत्तरोष्टौ तारागणाश्चरदनाः शमनश्च दंष्ट्रा तारागणाश्चरतनाः शमनश्च दंष्ट्रा तारागणाश्चरतना समनश्च दंष्ट्रा मायाविलास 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 हसितं स्वसितं समीरो हसितं स्वसितं समीरो हसितं स्वसितं समीरो जिह्वाजलं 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 वचनमेष सकुन्तभङ्क्तिः वचनमेष सकुन्तभङ्क्तिः वचनमेष सकुन्तभङ्क्तिः सिद्धादयः स्वरगणा मुकरन्ध्रमग्निः सिद्धादयः स्वरगणा मुकरन्दमग्निः सिद्धादयः स्वरगणा मुकरन्दमग्निः सिद्धादयः स्वरगणा मुकरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः देवाभुजास्तनयुगं तव धर्मदेवः देवाभुजास्तनयुगं तव धर्मदेवः पृष्टं त्वधर्म इह देव मनस्सुधांशुः पृष्टं त्वधर्म इह देव मनस्सुधांशुः पृष्टं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवः कुक्षिः समुद्रनिवः कुक्षिः समुद्रनिवः वसनं तु सन्त्ये वसनं तु सन्त्ये वसनं तु सन्त्ये शेभः प्रजापतिरसौ वृषणौ च मित्रः शेभः प्रजापतिरसौ वृषणौ च मित्रः शेभः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नकास्ते श्रोणीस्थलं मृगगणाः पदयोर्नकास्ते श्रोणीस्थलं मृगगणाः पदयोर्नकास्ते हस्त्युष्टरसैन्तवमुखा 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 गमनं तु कालः गमनं तु कालः गमनं तु कालः विप्रादिवर्णभवनं बदनाब्जबाहु
विप्रादिवर्णभवनं बतनाब्जबाहू विप्रादिवर्णभवनं बतनाब्जबाहू चारूरुयुग्मचरणं करुणाम्बुधे ते चारूरुयुग्मचरणं करुणाम्बुधा ते चारूरुयुग्मचरणं करुणाम्बुधे ते संसारचक्रमयि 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 चक्रधरक्रियास्ते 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 संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः वीर्यं महासुरगणोऽस्ति कुलानि शैलाः वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाट्यः सरित्समुदयस्तरवश्च रोम नाट्यः सरित्समुदयस्तरवश्च रोम जीयादितं वपुरनिर्वचनीयमीश जीयादितं वपुरनिर्वचनीयमीश जीयादितं वपुरनिर्वचनीयमीश ईतृक्जगन्मयवपुस्तव कर्मभाजाम् ईतृक्जगन्मयवपुस्तव कर्मभाजाम् ईतृक्जगन्मयवपुस्तव कर्मभाजाम् कर्मावसानसमये स्मरणीयमाहुः कर्मावसानसमये स्मरणीयमाहुः कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते तस्यान्तरात्मवपुषे विमलात्मने ते तस्यान्तरात्मवपुषे विमलात्मने ते वातालयातिपनमोऽस्तु निरुन्तिरोखान् वातालयातिपनमोऽस्तु निरुन्तिरोखान् वातालयातिपनमोऽस्तु निरुन्तिरोखान् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।